अथ श्री दुर्गा सप्तशती द्वितीयोऽध्यायः विनियोगः। ॐ मध्यमचरित्रस्या विष्णुर्ऋषिः महालक्ष्मीर्देवता उषडिक्षन्दः साकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपम् श्री महालक्ष्मी प्रीत्यर्थं मध्यमचरित्रपाठे विनियोगः। ध्यानम् ॐ अच्छस्रक्परशुङ्गदेशकुलिशं पदमं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सेवे शैरभमर्दिनीमिहमः लक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच ॐ देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवा निद्रोभून्महिषासुरः ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुणध्वजौ यथावृत्तिं तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशा कथयामासुर्देवाविभवविस्तरम् सूर्येन्दाग्निनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारां स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितम् शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं शमगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभुन्नारे व्याप्तलोकत्रयं त्विषा यदभुच्छाम्भवं तेजस्तेनाजायत तन्मुखम् याम्येन च भवान् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितं वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ दङ्गुल्योर्गतेजसा
वसूनाञ्चकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः शम्भूताः प्रजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजस्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिव ततः समस्तदेवानां तेजोराशिषमुद्भवाम् तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवान् शापं बाणपूर्णे तथे खुदि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावदाद्गजात् कालदण्डाद्दमो दण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम् शमस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटिकानि च अर्धचन्द्रं तथा शुभ्रं केयूरां सर्वबाहुषु नूपुरौ विमलौ तद्वग्रेवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तां स्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परसुञ्चाति निर्मलम् अस्त्राण्येकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाः समहीधराः जयेति देवा समुदा तामूजुः सिंहवाहिनी तुष्टुभुर्मुनयः सैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः
सन्नद्धाखिल सैन्यास्ते समुत्तस्तु हृदायुधाः। आह किमेतदिति क्रोधादाभाष्यमयि सा सुरः। अभ्यदावद तं शब्दमशेषैरसुरैर्वृतः। सददर्श ततो देवीं व्याप्तलोकत्रयान्त्विषा। पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बराम्। क्षोभिता शेषपातालां धनुर्जानिस्वनीनताम्। दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम्। ततः प्रवृते युद्धं तया देव्या शिरद्विषाम्। शस्त्रास्त्रैर्बहुधा मुक्तैरादिपित्तदिगन्तरम्। महिषासुरसेनानिश्चिक्षुराख्यो महासुराः। युयुधे चामरश्चैन्यश्चतुरङ्गबलान्वितः। रथानामयुतैः षड्भिरुदग्राख्यो महाशुरः। अयुध्यतायुतानां च सहस्रेण महाहनुः। पञ्चाशद्भिश्च नियुतैरसिलो मा महाशुरः। अयुतानां शतैः षड्भिर्भास्कलो युयुधे रणे। गजवाजिसहस्रौघैरनेकैः परिवारितः। मृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यता। बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः। युयुधे संयुगे तत्र रथानां परिवारितः। अन्ये च तत्रायुतशो रथनागहयैर्वृताः। युयुधुः संयुगे देव्या शः तत्र महासुराः। कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा। हयानां च वृतो युद्धे तु तत्राभून्महिषासुरः। तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा। युयुधुः संयुगे देव्या खड्गैः परशिपट्टिशैः। केचिच्चिक्षिपुः शक्ति केचित् पाशांस्तथा परे। देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः। शापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका। लीलयैव प्रचिच्छेदनिजशास्त्रास्त्रवर्षिणी। अनायस्तानना देवी स्तूयमाना सुरर्षिभिः। मुमोचासुरदेहेषु शास्त्राण्यस्त्राणि चेश्वरी। सोऽपि क्रुद्धो धुतशटो देव्या वाहन केसरी। चचारासुरसैन्येषु वनेष्विव हुताशनः। निःश्वासान्मुमचेयांस युध्यमाना रणेऽम्बिका। त एव सद्यः सम्भूता गणाः शतसहस्रशः। युयुधुस्ते परशभिर्भिन्दिपालाशिपट्टिशैः। नाशयन्तो सुरगणान् देवी शक्त्युपविन्हृताः। अवादयन्तपटहान् गणाः शङ्खास्तथा परे। मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे। ततो देवि त्रिशूलेन गदया शक्तिवृष्टिभिः।
खड्गादिभिश्च सतसो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुशलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नास्सूलेन वक्षसि निरन्तराः सरौघेण कृताः केचिद्रणाजिरे स्येनानुकारिणः प्राणान् मुमुचिस्त्रदशार्दनाः केषाञ्चिद्बाहवश्छिन्नग्रीवास्तथा परे शिरां शिपेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यामहाशुराः एकबाह्वाक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुयुधिर्देव्या गृहीत परमायुधाः नन्द्रितुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टपाडयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागैश्वै रसुरैश्च वसुन्दरा अगम्या सा भवत्तत्र यत्राभूत् स महारणः सोडितौघा महानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन्धुतकेशरः शरीरेभ्यो मरारीडामसूनिव विचिन्वति देव्या गणैः सतैस्तत्र कृतं युद्धं महासुरैः यथैषां तुतुसुरदेवा पुष्पविष्टो मुचो दिवि ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्याः सन्तु मम कल्याणः द्वितीया श्रीजगदम्बार्पणमस्तु।